परमहंसपरिव्राजकाचार्यवर्य परमहंसपरिवा अका आर्य अवज्र पदवाक्यप्रमाणपारावारपारेण पदवाक्क्यप्रमाणपारावारपारेण यमनियमासनप्राणायामप्रत्याहारधारणाध्यानसमाध्यष्टाङ्गयोगानुष्ठाननिष्ठ जमणि अमा सणपाणा धानसमाहि अट्ठाङ्गजोगानुठ तपश्चक्रवर्ती तवश्चक्रवत्ती अनाद्यविच्छिन्न श्रीशङ्कराचार्यगुरुपरम्पराप्राप्त अणादविच्छीण श्रीशङ्कराचार्य अगुरुपअम्प आप्त षड्दर्शनस्थापनाचार्य छद्दं सण्ठापणाचार्य व्याख्यानसिंहासनाधीश्वर वाक्खाणसिहासनाधीसर सकलनिगमागमसारहृदय स अलनि अमाअमसारहि अ सांख्यत्रयप्रतिपादक सांखत्त अप्पडिवाद वैदिकमार्गप्रवर्तक वे इ अमग्गप्पवत्त सर्वतन्त्रस्वतन्त्र सर्वतन्तसतन्त्र आदिराजधानी आ इराअी कर्णाटक सिंहासनप्रतिष्ठापनाचार्य कन्नाड असिहासन श्रीमद््राजाधिरजगुरुभूमण्डलाचार्य श्रीमद्राआर अगुरुभूमण्डलाचार्य ऋष्यशृङ्गपुरवराधीश्वर इस्ससिंगपुरवराधीसर तुङ्गभद्रातीरवासी तुङ्गहद्दातीरवासी श्रीमद्विद्याशङ्करपादपद्माराधक श्रीमद्विद्यासं अरपाअपाुमाराह श्रीमज्जगद्गुरु श्रीमज्जग्गुरो श्रीमद् अभिनवविद्यातीर्थमहास्वामी गुरुकरकमलसञ्जाता श्रीमद् अभिनवविद्यातीर्थमहास्वामि गुरु श्री गुरुकरकमलसञ्जा श्रीभारतीर्थमहास्वामिनां चरणारविन्दयोः साष्टाङ्गप्रणामान् समर्पयामः श्रिरिभार इतीर्थमहासामिनं चलनारविन्दानं साष्टाङ्गप्रणामान् समपजामो।